एवमेवं प्रावृट् शब्दमाश्रित्य गूढ उको इति तत् कर्तव्यम्। एवं तत्र कृतमासीत् नद्यः इति। भूषास्ता नियतं हि घोटपरिहृत्तापापहारे रताः भूषास्ता नियतं हि घोटपरिहृत्तापापहारे रताः नियतं हि घोटपरिहृत्तापापहारे घोटको नाम अश्वः अश्व घोट एव घोटकः घोटपरिहृत्तापापहारे घोट एव घोटकः हृदः तापापहारे रताः नद्यः। एवं गूढौको निवः प्रवृत्ततनवः गूढस्थानात् प्रवृत्ततनवः प्रवृत्ततनवः नद्यो जगद्धारिकाः आमां नद्यो जगद्धारिकाः नानाङ्ग्लौ प्रतिबिम्बपोषणपराः नद्यः नानास्थानेषु प्रवहन्ति चन्द्रबिम्बाः अपि अनन्तायन्ते नानाङ्ग्लौ प्रतिबिम्बपोषणपराः ग्लौ प्रतिबिम्ब चन्द्रप्रतिबिम्ब ग्लौ शब्दः एव आश्रितः नाना अंचतीति नानाङ् अंचतीति नानाङ्ग्लौ प्रतिबिम्बपोषणपराः वीची विलासान्विताः अत्र भवद्भिः सोढुं गोत्राक्षमते कृतम्। अत्र तु गाढुं गोप्रचयं सलीलविहृतौ स्वं कल्पयन्त्यः प्रियाः इति कृतम्। आमां गाढुं गाहते इति आमामां गाढुं गोप्रचयं सलीलविहृतौ स्वं कल्पयन्त्यः प्रियाः इति स्वं कल्पयन्त्यः इति तत्र घोटपरिहृत्तापापहारे घोटपरि मया तु यथोपदिष्टं स्वीकृतं। प्रावृड् इत्यादि मार्गः तत्काले न स्फुरितः आसीत् अतः विपृड् विपाड् इत्यादि मार्गाः सोढुङ्गोत्राक्षमते कोटपरिलुठन्नदी प्रवाहं वै मीनानां ग्लोजादिविपाड